श्रीः श्रीमते रामानुजाय नमः श्रीमदे निगमान्तमहादेशिकाय नमः श्रीकुलशेखरदिव्यसूरीकृता श्रीमुकुन्दमाला श्रीरङ्गरामानुजमहादेशिकाय नमः कुश्यते यस्य नगरे रङ्गयात्रादिनेदिने दिने दमगं वन्दे राजानं गुलसेगरम् श्रीवल्लभेदि वरदेति दयापरेदि, परेदि भक्तप्रियेति दि, दि नादेति नागशयनेति जगन्निवासे द्यालाबनं प्रतिपदं गुरुमे मुगुन्त जयतु जयतु देवो देवकीनन्दनोऽयं जयतु जयतु कृष्णो वृष्णिवं सप्रदीपगा जयतु जयतु मेघ कोमलाङ्गो जयतु जयतु बारनासो मुकुन्दगा मुकुन्दमूर्त्ना प्रतिपद्ययाचे भवन्त मेघान्दमियन्दमत्तम् अविस्मृतिस्त्वच्चरणा रविन्दे भवे भवे भवेमेस्तु भवत्प्रसादात् नागं वन्दे दवचरणयो मन्त्वमत्वन्त्वहेतोः गुम्बीबाघं गुरुमभिहरे नारकं नाबनेतुं रम्या रामामृदुदनुलता नन्दने नाभिरन्तु भावे भावे हृदयभवने भवने भवन्तम् भवन्तं नास्ता धर्मे नवसुनिचय सुनिचयन्नैव कामो बभोके यत्यद्भव्यं भवतु भगवन् पूर्वकर्मानुरूपं ये तत्प्राप्त्यं मम बहुमतं जन्म जन्मान्तरेभित्पादाबोरु युगगदानिश्चला भक्तिरस्तु दिवि वा भुवि वा ममास्तु मासो नरगेवा नरगान्दगप्रकामम् अवतीरितसारचारविन्तौ चरणौ ते मरणे विचिन्तयामि कृष्णत्वदीयपदपङ्गजपञ्जरान्तम् अद्यैव मे विसतु मानसराजघं सघा प्राणप्रयाणसमये गभवादभित्तैः कण्डावरोदनविदौ स्मरणं गुदस्ते चिन्तयामि हरिमेव सन्दतं मन्द मन्दहसिदाननाम्बुजं नन्दगोपदनयं परात् परं नारदादि मुनिवृन्दवन्दितम् रचरणसरोजे गान्धिमन्नेत्र मेणे श्रममुषिभुज वेशिव्याकुले कादमार्गे हरिसरसि तेजो तेजोजलौकं भवमरुपरिगिन्न केदमद्य त्यजामि सरसिजनयने ससङ्गचक्रे मुरविधिमा विरमस्वचित्तरन्तु सुगधरमपरं न जातु हरिचरण स्मरणामृतेन तुल्यम् અડિયેન રામાનુજadasan લોકા સમસ્તા સુખિનો ભવંતુ સર્વે જના સુખિનો ભવંતુ